गणेश कवचम् ये शोति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा। दैत्यानाविधा दुष्टा साधु देवद्रुमकला अतोस्य कंठे किंचित्यं रक्षां संबद्धुमर्णसी ध्यायेत् सिंहगतं विनायकममुं दीर्बाहु मध्ये युगे त्रात्रायां तु। वाहनममुं षड्बाहुकं सिद्धं ईद्वापरे तु गजाननं युगभुजं रक्तांगरागं विभुं तुर्ये तु द्विभुजं सितांगरुचिरं सर्वार्धरं सर्वदा। विनायकस्मिकां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्य श्रोष्ठपल्लवौ। जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्दधः। गणेशस्तु मुखं पातु कंठं पातु गणाधिपः स्कंदौ पातु गजस्कंदः स्तने विज्ञ विनाशनः हृदयं गणनादस्तु हेरम्बो जठरं महान् धराधरः पातु पाष्णौ पृष्ठं विज्ञहरस्मुभः लिंगं गुह्यं सदा पातु वक्रतुंडो महाबलः गजक्रीडो जानुजंगो वूरु मंगलकीर्तिमान् एकदंतो महाबुद्धिः पादौ गुल्पौ सदावतु। क्षिप्रप्रसादनो बाहुपाणी आसप्रपूरकः अंगुलीच नखान् पातु पद्महस्तो रिनासनः सर्वांगानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्तग्रतः पातु प्रमोदः पृष्टक्तोवतु राज्यां रक्षतु बुद्धी स आज्ञेयां सिद्धिदायकम्। दक्षिणस्यामुमाप्रुतो नैभ्युतां तु गणेश्वरः प्रतीच्यां विज्ञहर्ता व्याद्वाययां गजकर्णकः कौबेर्यां निधिपः पायादीशान्याविसनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विज्ञहृत् राक्षसासुरबेतालग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजस्तत्त्वमसुत्रुती। ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तदाकुलम् ईव पुर्दनं च धान्यं च गृहं दारासु तान्नकीं सर्वायुधदरः प्रातोन्मयूरेशो वतात् सदा। जानुकं पातु गजास्वान् विकटोवतु भूर्जपत्रे लिखित्वेदं यः कंठे धारयेत् सुदीह न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसंध्यं जपते यस्तु वज्रसार तनुर्भवेत् यात्राकाले पटेद्यस्तु निर्विघ्नेन फलं लभेत्।
काले पटेद्यस्तु विजयं चाप्नुयाद्वं मरणोच्चाटनार्कश स्तंभ मोहन कर्मिणी सप्तवारं जपेदेत्तनानामेकविंशतिः ततत्फलमवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पटेत्तावदिनानि यः कारागृहगतं सद्यो राज्ञाव्यजं च मोचयोत् राजदर्शनवेलायां पटेदेतत्त्रिवारतः स राजानं वंशं नीत्वा प्रकृतिर्च सम्भाञ्जयेत् इदं गणेशकवचं कश्यपेन सविरितम्। मुद्गलाय च तेनादमाण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देहं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाध्या स भवेत् व्याचित् राक्षसासुर बेताल दैत्य दानव संभवाः। इति श्री गणेश पुराणे श्री गणेश कवचम् संपूर्णम्।